ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूरीदुकूलचौराय तस्मै कृष्णाय नमः। संसारं हि रहस्य बीजाय चूडामणिकृतभिरुबलैकृतवासुभिः भवो भवतु भव्याय लीलाताण्डवपण्डितः लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिदं भारद्वाजकुलां बुधौ विधुमिव श्रीगौरवास्याम्बुजात् विज्ञातवासेशमतं मितेन वचसा सिद्धान्तमुक्तावली गूढार्थां स्तनुते यथामति महादेवः परेषां मुदे। आसक्तिरित्यत्रैव एतावत्पर्यन्तं यत्पदार्थस्य यत्पदार्थेन सह अन्वयः तात्पर्यविषयीभूतः तयोः नाम तद्वाचकपदयोः अव्यवधानेन उपस्थितिर् आसक्ति अव्यवधानेन अव्यवधानम् आसक्तिः तद्विषयकञ्च ज्ञानं कारणं तथा च पद अव्यवधानेन पदोपस्थितिः इत्यत्र पर्यवसितं। तर्हि मौनिश्लोकादिस्थलेपि तत्र पदं तु तत्र अवश्यं तत्र योजनावाक्यवत् तत्रापि अपेक्षते इत्यादिकं तत्र विरदमार्तम्। इदानीम् आशङ्का ननु अव्यवधानेन पदोपस्थितिः शाब्दबोधे कारणमित्युक्तम् अनेक पदघटितवाक्यस्थले अव्यवधानेन पदोपस्थित्य संभवात्। छत्रीकुण्डलीवासस्वी देवदत्तः इत्यस्ति। अव्यवधानेन पदोपस्थितिर्नाम पदज्ञानं, पदज्ञानं नाम शब्दज्ञानं, शब्दज्ञानं चेत् किं भवति? शब्दः क्षणिकः। एवं शब्दज्ञानमपि क्षणिकमित्येव खलु वक्तव्यं। योग्यविशेषगुणानां स्तोत्रवृत्तिविशेषगुणनाश्यत्वम् इति नियमेन तत्र अव्यवधानेन पदानाम् उपस्थितिः इति तु न सम्भवति। यदा द्वितीयज्ञानं पदज्ञानं जायते तदा प्रथमपदज्ञानं तावत् नश्यति। तर्हि अन्तिमपदज्ञानावसरे सर्वेषां पदानाम् उपस्थितिः खलु अपेक्षते अव्यवधानेन, तदानीमेव खलु तस्मात् वाक्यात् शाब्दबोधो जायते। तद् नास्ति इति कृत्वा कथं वा सम्भवति? ननु यत्र छत्रीकुण्डलीवासस्वी देवदत्तः इत्युक्तं तत्र तत्र उत्तरपदस्मरणेन पूर्वपदस्मरणस्य नाशात् अव्यवधानेन तत्पदस्मरणासम्भवः इति चेन्न। प्रत्येकपद अनुभवजन्य संस्कारैः चरमस्य तावत्पदविषयकस्मरणस्य अव्यवधानेनोत्पत्तेः। तर्हि तत्र समूहालम्बनात्मकं तत्र पदविषयकं सर्वपदविषयकं नानापदविषयकं स्मरणं तत्र जायते, तदुत्तरं तत्र शाब्दबोधो भवति इत्यतः क्लेशः नास्ति। अव्यवधानेनोत्पत्तेरिति नाम अभेदेपि अव्यवधान संभवात् अभेदे अपि अभेदेपि अव्यवधान संभवात्। अभेदे नाम तत्तत्पद स्मरण व्यक्तीनां परस्परम अभेदेपि तत्र किम् अव्यवधानं संभवति। तथा च किं जातं? तत्तत्पदविषयक समूहालम्बनात्मकं समूहालम्बनम् एकमेव स्मरणं भवति इत्यत्र पर्यवस्यति इति। ननु तद्विशेष्यक तत्प्रकारक स्मृतिं प्रति तद्विशेष्यक तत्प्रकारक संस्कारत्वेन जनकत्वात् कथं प्रत्येक पद संस्कारैः नानापदविशेष्यकं स्मरणम्? तर्हि किमस्ति? अनुभव संस्कार स्मरणानां समानव्यक्तिकत्वं समानविषयकत्वम् इति नियमः। तथा च यद्विशेष्यक यत्प्रकारक संस्कारः तेन संस्कारेण तद्विशेष्यक तत्प्रकारकमेव स्मरणं जायते। अत्र किमुक्तं? नानापदविषयक संस्कारैः एकं समूहालम्बनं तावत् पदविषयकं स्मरणं जायते इत्युक्तं तत् कथं? छत्रिपदविषयक संस्कारस्य कुण्डलिपदविषयक स्मरणजनकत्वं तु न सम्भवति। किन्तु किमुक्तं? सर्वैः संस्कारैः एकं स्मरणं जायते इत्युक्तौ सर्वेषां संस्काराणां तत्र कारणत्वम् उक्तं भवति इति। इदं कथं सम्भवति? भिन्नविषयकत्वात् इति चेत् तत्रोच्यते यथा वा नानासन्निकर्षैः एकप्रत्यक्षस्य इव नानासंस्कारैः एकस्मरणोपपत्तेरपि सम्भवात्। तथा च यथा घटचक्षुसंयोगस्य पटप्रत्यक्षांशे कारणत्व अभावेपि घटचक्षुसंयोग पटचक्षुसंयोगाभ्याम् एकं प्रत्यक्षं जायते। घटेन सह चक्षुरिन्द्रियस्य विद्यमानसंयोगस्य सन्निकर्षस्य पटविषयकप्रत्यक्षकारणत्वं नास्ति। एवमेव पटसन्निकर्षस्य चक्षुः पटसंयोगस्य घटविषयकप्रत्यक्षजनकत्वं नास्ति। किन्तु यत्र घटपटाभ्यां विद्यमानसन्निकर्षाभ्यां
चक्षुसंयोगरूपा सन्निकर्षाभ्यां घटपटविषयकम् एकं प्रत्यक्षं जायते। तथा च किं जातं घटविषयकत्वे घटसन्निकर्षस्य पटविषयकत्वे पटसन्निकर्षस्य प्रयोजकत्वम्। एवमेव छत्रिविषयकसंस्कारस्य छत्रिविषयकत्वे स्मरणे प्रयोजकत्वम्। स्मरणे छत्रिविषयकत्वे इदं प्रयोजकं न तु कुण्डलिविषयकसंस्कारस्य तत्र प्रयोजकत्वम्। एवं रूपेण नानासंस्कारैः यथा वा एकं नानाविषयकं प्रत्यक्षं जायते तद्वत् नानासन्निकर्षैः नानाविषयकम् एकं समूहालम्बनात्मकं तत्र स्मरणं भवितुमर्हति विरोधाभावात्। बाधकं किमपि नास्ति। तथा तत्तत् पदगोचरसंस्कारस्य भिन्नविषयकत्वांशे अजनकत्वेपि तदेव तत्तद्गोचरसंस्कारस्य नाम छत्रिविषयकसंस्कारस्य कुण्डलिविषयकसंस्कारस्मरणजनकत्वं यद्यपि नास्ति भिन्नविषयकत्वांशे अजनकत्वेपि तत्तत् संस्कारजन्यं स्मरणम् एकमेव जायते बाधकाभावात्। किं बाधकमिति वक्तव्यम्। यदि केवल छत्रिविषयकः एव संस्कारः अस्ति कुण्डलिविषयकसंस्कारः नास्ति परं स्मरणं तु कुण्डलिविषयकस्मरणं जायते इति यद्युच्येत तर्हि क्लेशः। एवं खलु कुण्डलिविषयकसंस्कारं विना कुण्डलिविषयकस्मरणं न भवति। किन्तु प्रकृते तथा नास्ति। यो यः यद्यत्पदं स्मरणे विषयः तस्य सर्वस्यापि पदस्य संस्कारस्तु पूर्वमस्ति वा न वा अस्ति। इदं केवलं तत्र किं भिन्नम् इत्युक्तौ तावत् संस्कारैः तावन्ति स्मरणानि जायन्ते इति नास्ति। तावत् संस्कारैः एकं स्मरणं जायते तत्र किमपि बाधकं नास्ति इत्यतः क्लेशः नास्ति इति जातम्। अन्यथा कथमन्यथा नानावर्णैः एकस्मरणम् अन्यथा एवं रूपेण नानासंस्काराणाम् एकस्मरणजनकत्वाभावे नाङ्गीक्रियते तर्हि इदानीं नानापदस्थले त्वया उक्तं किन्तु प्रत्येकं पदमेव स्वीकुर्मः। पदं वर्णघटितं भवति। घटः इत्यत्र घकारोत्तर अकारोत्तर टकारोत्तर किम् अकारोत्तर विसर्गः इति एतावन्तः वर्णाः सन्ति तत्र। तर्हि प्रथमवर्णविषयकज्ञानेन द्वितीयवर्णविषयक प्रथमवर्णविषयकज्ञानं द्वितीयवर्णविषयकज्ञानेन नङ्क्ष्यते। तर्हि तत्र कथं वा नानावर्णविषयकसंस्कारात् यदि तावद्वर्णविषयकम् एकं स्मरणं पदस्मरणात्मकं यदि ज्ञानं न कल्प्यते तर्हि पदज्ञानमेव न सम्भवति इति कृत्वा तत्र शाब्दबोधः कुत्रापि न स्यात्। अन्यथा नानासंस्काराणां स्मरणजनकत्वाभावे नानावर्णैः नानावर्णानां प्रत्येकसंस्कारैः इत्यर्थः एकं स्मरणं नानावर्णगोचरम् एकं स्मरणं पदस्मरणवत् इत्यर्थः नैव जायेत। तथा च आशुतरविनाशिनां तथा च इति नास्ति आशुतरविनाशिनां क्रमिकाणां पदजन्यपदार्थोपस्थितीनामपि मेलन असम्भवात् सर्वत्र शाब्दबोधे पदजन्यपदार्थोपस्थितिः समूहालम्बनात्मिकैव कारणम्। एवञ्च सर्वत्र युगपदेव सकलपदार्थानां विशेष्ये विशेषणम् इति न्यायेनैव शाब्दबोधः न तु विशिष्टस्य वैशिष्ट्यमिति रीत्या तज्जनकविशेषणतावच्छेदकप्रकारनिर्णयस्य पूर्वम् अभावादिति प्राचीनमतं दर्शयति। प्राचीनानां मतं किमस्ति इत्युक्तौ किं खलेकपोतन्यायेन तत्र किं शाब्दबोधो जायते इति उच्यते। पदार्थोपस्थितयः अपि किं परस्परं किं नश्यन्ति खलु। प्रथमपदार्थोपस्थितिः द्वितीयपदार्थोपस्थित्या नश्यति। एवं रूपेण अन्तिमपदार्थोपस्थितिकाले किमपि पदार्थोपस्थितिः पूर्वपदार्थोपस्थितिरेव नास्ति पदजन्यपदार्थोपस्थितिरेव नास्ति। तर्हि तत्र शाब्दबोधः कथम् इत्युक्तौ तर्हि तत्र अवश्यम् अन्तिमपदार्थोपस्थित्यनन्तरम् अथवा अन्तिमपदार्थोपस्थितिकाले समूहालम्बनात्मिक एव पदार्थोपस्थितिर्जायते इति वक्तव्यम्। तावत् पदार्थ विषयक समूहालम्बनात्मक यथा वा पदस्थले
पदस्मरणस्थले तावत् पदविषयकम् एकं स्मरणम् इति तद्वदेव पदार्थोपस्थितिस्थले अपि तथैव वक्तव्यम् शाब्दबोधेऽपि ते पृथगेव तथैव भान्ति न तु एकत्र अपरम् इति रीत्या तर्हि विशेष्ये विशेषणं तत्र च विशेषणम् इति रीत्या विशिष्टवैशिष्ट्यावगाहि शाब्दबोधः इति यदि स्वीक्रियते न किम् अत्र तर्हि द्वेधा गतिः विशेष्ये विशेषणं नाम विशेष्ये विशेषणम् अस्ति विशेष्ये विशेषणे विशेषण अन्यद्विशेषणं तत्र विशेषणतावच्छेदकं नाम कथं भवति इत्युक्तौ अस्य उपरि युतमस्ति एतस्य उपरि तदस्ति तावदेव एतेषां सर्वेषां मिलित्वा एकं यूनिट् इति किमपि नास्ति इदं विशेष्ये विशेषणम् इति रीत्या शाब्दबोधः नाम कथं भवति इत्युक्तौ चत्वारः पुस्तकाः सन्ति इदमेकम् इदं विशेष्यं तस्योपरि विशेषणं तस्योपरि विशेषणतावच्छेदकं तस्योपरि अन्यद्विशेषणं विशेषणतावच्छेदकेपि विशेषणं न भवतु न विशेषणतावच्छेदकतावच्छेदकं तथा सम्भवति खलु किं सर्वं मुकुटवद्राजवद्रथवद्भूतलम् इति यत् स्वीक्रियते तर्हि तत्र कथं तर्हि कः भेदः इत्युक्तौ यदा विशेष्ये विशेषणं तत्र च विशेषणम् इति यदि स्वीक्रियते इदं सर्वं मिलित्वा एकम् इति वत् न भवति विशिष्टवैशिष्ट्यावगाह्यबोधः इत्यत्र इदं सर्वं मिलित्वा एकम् एतद्विशिष्ट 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 इत्यनेन इदं सर्वम् एकीभूतम् एवं रीत्या कुतो न जायते शाब्दबोधः इत्यस्य तेषाम् अभिप्रायः कः इत्युक्तौ विशिष्टवैशिष्ट्यावगाह्यबोधे विशेषणतावच्छेदकप्रकारकज्ञानं कारणम् इति वक्तव्यं तर्हि विशिष्टवैशिष्ट्यावगाह्यबोधात् शाब्दबोधात् प्राक् विशेषणतावच्छेदकं प्रकारकं नाम घटमानय इत्युक्तौ आदौ घटीयं कर्मत्वम् इति अवान्तरवाक्यार्थबोधः तदुत्तरं घटकर्मकमानयनम् इति महावाक्यार्थबोधः इति वक्तव्यं स्यात् किन्तु पदार्थोपस्थितिस्तु तथा न सम्भवति इत्येतेषाम् अभिप्रायः अतः ते किं वदन्ति इत्युक्तौ किं विशेष्ये विशेषणमिति न्यायेनैव शाब्दबोधः न तु विशिष्टस्य वैशिष्ट्यमिति रीत्या किमर्थं विशिष्टस्य वैशिष्ट्यं विशिष्टवैशिष्ट्यावगाही यदि बोधः जायते तर्हि तज्जनक विशेषणतावच्छेदकप्रकारकनिर्णयस्य पूर्वम् अभावात् न तथा शाब्दबोधः किन्तु सर्वत्र विशेष्ये विशेषणमिति रीत्येव शाब्दबोधः अतः सर्वत्र समूहालम्बनात्मक पदार्थोपस्थितिः जायते तदुत्तरं ते पदार्थाः तत्र नाम कथं भवति इदं विशेषणम् इदं विशेष्यं तस्योपरि विशेषणं तस्योपरि अन्यद्विशेषणम् इति रीत्या तेषां सर्वेषाम् एवं युगपदेव तेषां सर्वेषां शाब्दबोधः न तु आदौ इदं तस्योपरि इदम् अथवा आदौ विशेषणं विशेषणतावच्छेदकज्ञानं तदुत्तरं तद्विशिष्टज्ञानं तदुत्तरं तद्विशिष्टज्ञानम् इति रीत्या न इति तेषाम् अभिप्रायः तदेव उच्यते परं द्वित्यादिना परन्तु तावत्पदार्थानां स्मरणात् एकदैव खलेकपोतन्यायात् तावत्पदार्थानां क्रियाकर्मभावेन अन्वयबोधरूपः शाब्दबोधो भवति इति केचित् न वृद्धायुवानस्य शवः कपोताखले यथामि युगपत्पतन्ति यथैव सर्वे युगपत्पदार्थाः परस्परेणान्वयिनो भवन्ति तर्हि खले यथा वा युगपत्पतन्ति तर्हि तद्वदेव किं वृद्धा युवानः शिशवः इत्यनेन किम् अभिप्रेतम् विशेष्यं विशेषणं विशेषणतावच्छेदकम् ते सर्वे युगपदेव पतन्ति खलु जाले युगपदेव पतन्ति तथैव सर्वेपि पदार्थाः युगपदेव तत्रापि पतन्ति इति खलेकपोतन्यायः इति उच्यते अस्य एकदैव न तु घटमानयेत्यादौ प्रथमं घटीया कर्मते इत्येवं बोधः तदनन्तरं च घटकर्मकमानयमित्यादि बोधः इत्यादि क्रमेणेत्यर्थः अवगतम् वृद्धायुवानः इत्यस्य तदाहुः इत्यादि अत्र वृद्धयुवशिशुभिः कपोतैः चिरतर चिरसन्निहित कालोक्तानां पदार्थानां साम्यं बोध्यम् एवं रूपेण नाम प्रथमः यः शाब्दबोधः सः वृद्धः तदुत्तरं शाब्दबोधः न पदार्थोपस्थितिः सः वृद्धः इति तदुत्तरं युवा इत्यनेन तदुत्तरं द्वितीयः यः या पदार्थोपस्थितिः सः युवा इति
शिशवः इत्यनेन अन्तिमाया पदार्थोपस्थितिः सा शिशुः इति। एते सर्वेपि युगपदेव शाब्दबोधे विषयाः भवन्ति, न तु परस्परम् अन्वयिनः भूत्वा पुनः अन्यत्र इति तथा न भवन्ति इति अभिप्रायः। पदार्थानां तदेव केचिदित्यनेन सूचितम् अस्वरसं प्रकाशयन् मतान्तरमाः अपरेत्विति यद्यदिति यद्यदाकाङ्क्षितं योग्यं सन्निधानं प्रपद्यते तेन तेनान्वयिनः स्वार्थः पदैरेव अवगम्यते। तर्हि आदौ यद्यदाकाङ्क्षितं तेन तेन सह अन्वितं सत् शाब्दबोधं जनयति, अवान्तरशाब्दबोधं, तदुत्तरं महावाक्यार्थबोधः जायते। स्वाकाङ्क्षितं स्वार्थयोग्यं यद्यत् सन्निधानं प्रतिपद्यते प्रपद्यते नाम स्वार्थोपस्थितिविषयो भवति तेन तेनैव अन्वितः स्वार्थः पदैः प्रथमम् अनुभाव्यते अनन्तरं च महावाक्यार्थबोधः इत्यर्थः। एवञ्च पूर्वोक्तसमूहालम्बनात्मकं पदार्थस्मरणं विनापि निर्वाहः इति भावः। अत्र पदार्थस्मरणं सर्वविषयकं समूहालम्बनात्मकम् इत्यादिकं नापेक्षते। घटीयं कर्मत्वमिति घटम् इत्यनेन आदौ एकः पदार्थोपस्थितिः, तदुत्तरम् अवान्तरवाक्यार्थबोधश्च जायते, तदुत्तरमेव घटकर्मकमानेनवित महावाक्यार्थबोधः इति। न च घटमानीयेत्यादौ चरमपदार्थस्मृतिकाले घटादिपदार्थस्मृतेर्नाशात् समूहालम्बनस्मृतिरावश्यकी इति वाच्यं। तर्हि अपेक्षते खलु घटविषयकस्मृतिः पदार्थस्मृतिः, यथा आनयनविषयकपदार्थोपस्थितिरस्ति तस्मिन् काले नास्ति, अतः तदा आनयन विषयक पदार्थोपस्थिति काले घट विषयकत्वमिति तत्र समूहालम्बनात्मक उपस्थितौ कल्पनीयं खलु इति चेत् तथा नास्ति। तत्र घटस्मरणनाशेऽपि घटीया कर्मतेत्याकारक अवान्तरबोधस्यैव पदार्थोपस्थितित्वेन तेनैव घटकर्मकमानयनम् इत्यादि महावाक्यार्थबोधनिर्वाहात्। तर्हि किमस्ति, भवान् किं वदति इत्युक्तौ घटविषयकपदार्थोपस्थितिः नष्टा इति। सत्यं, घटविषयकपदार्थोपस्थितिस्तु नष्टा। मया किम् उच्यते, अस्माभिः किं न नवीनैः किं वदन्ति, तत्र तथा नास्ति, घटविषयकशाब्दबोधोऽपि जातः अवान्तरः। अयम् अवान्तरशाब्दबोधः एव किं पदार्थोपस्थितिरूपेण भवति, तदुत्तरं महावाक्यार्थबोधः सोऽपि विषयः भवति। महावाक्यार्थबोधः चरमपदार्थोपस्थित्युत्तरं यः महावाक्यार्थबोधः तत्र इदं विशेषणतावच्छेदकप्रकारकज्ञानविधया कारणं भवति। क्लेशः नास्ति, यतः अवान्तरवाक्यार्थबोधरूपपदार्थोपस्थितिरस्ति इति कृत्वा। एवञ्च एतन्मते न हि पदजन्यपदार्थस्मृतित्वेन शाब्दबोधं प्रतिहेतुत्वम् अपि तु शाब्दबोध साधारणतादृशोपस्थितित्वेन तदेव उच्यते। पदजन्यपदार्थोपस्थितेः केन रूपेण कारणत्वं, स्मृतित्वेन कारणत्वं वा पदजन्यपदार्थ उपस्थितित्वेन, उपस्थितित्वेन नाम ज्ञानत्वेन कारणत्वं। तद् ज्ञानत्वं शाब्दबोधस्मरणसाधारणं। शाब्दबोधस्तु प्रत्यक्षरूपं नाम इदं किम्, इदं खलु प्रत्यक्षं नास्ति, किं प्रमा नाम अनुभवरूपमस्ति, अनुभवः खलु शाब्दबोधः। ततः अनुभवस्मृतिसाधारणज्ञानत्वेनैव पदार्थोपस्थितेः कारणत्वम्। अतः अवान्तरवाक्यार्थबोधस्यापि पदार्थोपस्थितित्वम् अस्ति। उपस्थितित्वं नाम किं, ज्ञानत्वं। ज्ञानत्वम् अनुभवस्मरणसाधारणम्। अतः स्मरणत्वेन न पदार्थोपस्थितेः कारणत्वम्, अपि तु ज्ञानत्वेनैव। अतः क्लेशः नास्ति। एवं चैतन्मते खण्डवाक्यार्थबोधपूर्वकः एव महावाक्यार्थबोधः। अत एव सर्वत्र खण्डवाक्यार्थबोधरूपस्य विशेषणतावच्छेदकप्रकारकनिश्चयस्य पूर्वं सत्त्वात् विशिष्टस्य वैशिष्ट्यमिति रीत्यैव महावाक्यार्थबोधः उत्पद्यत इति। अतः विशिष्टवैशिष्ट्यावगाही एव शाब्दबोधो जायते इति नवीनानां मतम्। एवं यत्र खण्डवाक्यार्थबोधनाशोत्तरं महावाक्यार्थबोधस्तत्रापि खण्डवाक्यार्थसमानाकारकं स्मरणं कल्पयित्वा विशिष्टवैशिष्ट्य बोधनिर्वाहः इत्याह तथैवेति। तर्हि यत्र खण्डवाक्यार्थबोधः अपि नष्टः, बृहत्पदं स्वीकृतं किमपि वाक्यं, तत्र आदौ खण्डवाक्यार्थबोधः जातः, किन्तु अनन्तरं तद् नश्यते। यथा यत्किञ्चित् भवति तत् क्षणद्वयमेव खलु तिष्ठति। तादृशस्थले पुनः तस्यैव स्मरणं कल्प्यताम्, खण्डवाक्यार्थबोधस्यैव स्मरणं कल्प्यताम्, न तु पदार्थोपस्थितेः इति अभिप्रायः। तथैव पदार्थस्मृत्या महावाक्यार्थबोधः इत्यप्याहुः। अत्रेदं बोध्यम्। यत्र खण्डवाक्यार्थबोधानन्तरं चरमपदस्मृतिः
तदुत्तरं तदर्थस्मृतिः तन्त्रखण्डवाक्यार्थानुभवस्य नाशात् समूहालम्बनास्मरणम् आवश्यकम् एवञ्च यत्र न विशिष्टवैशिष्ट्यबोधसामग्री तत्र विशेष्यविशेषणविपरीत्येव बोधः यत्र तावत् सामग्री तत्र विशिष्टस्य वैशिष्ट्यविपरीत्या इत्यन्यत्र विस्तरः। तर्हि एते किं वदन्ति, यत्र विशिष्टवैशिष्ट्यावगाही बोधसामग्री सम्भवति नाम विशेष्यण तावच्छेदकप्रकारकज्ञानं खण्डवाक्यार्थबोधरूपं सम्भवति तत्र विशिष्टवैशिष्ट्यावगाही बोधः, यत्र न सम्भवति तत्र विशेष्यविशेषणविपरीत्या बोधः। अतः केवलम् इदमेव स्वीकृत्य गन्तव्यम् इदं नापेक्षते इति नास्ति, उभयमपि यथा योग्यं तत्र स्वीकृत्य अग्रे गन्तव्यम्। अग्रे पदस्मृते स्मरणम् इत्यादि